व्यक्तमिदम् न किञ्चिदभवत्प्राक् प्राकृतप्रक्षये मायाम् गुणसाम्यरुद्ध त्वय्या कदायां लयम् नो मृत्युञ्च च समभो नानो न रात्रे स्थिति तत्रैकत्वमशिष्यता किल परानन्दप्रकाशात्मना ീവനി വഹ വിശ്വം കാര്യം വിഭോ ചില്ലീലിമേ ത്വതതമായൂ തദന്യസമോ ശക്തത്മന തിഷതാം നോ ചേത്കിം ഗഗന പ്രസൂന സദൃശം ഭൂയോ ഭേത്സംഭവ ദ്പരാർ കാഗതീക്ഷം തിസൃക്ഷാത് बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयम् माया दुःखलु कालशक्तिरखिला दृष्टम् स्वभावोऽपि च प्राथुर्भूय गुणान् विगासि विददुत्तस्य सहायक्रिया माया सन्निहितो प्रविष्टवपुषा साक्षीधिगीतो भवान् वेदैस्ताम् प्रतिबिम्बतो विविशिवान् जीवो विनैवापरः कालादिप्रतिबोधिताद भवदा सञ्चोदिता च स्वयम् माया सा खलु महानुच्यते तत्रा सौदृगुणात्मकोऽज महान् सत्त्वप्रदान स्वयम् खलु निर्विकल्पमहमेत्युत्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधगमहम् तत्त्वम् महान् गल्वसौ सम्पुष्टम्बकुलम् विष्णो भवल् सोऽहम् चत्रुगुणक्रमात्रिविदधा मासाध्य वैगारिको भूयस्तैजस तामसा विधिभवन्नाथ्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वादार्कपाश्यश्विनो വന്നീന്ദ്രാച്യുതമിത്രാൻ വിധിവിധി ശ്രീരുദ്രശാരീരഗാൻ ഭൂമന്മാനസബുദ്ധ്യഹ്രതിമളന് ചിത്വൃത്യൻ വിധം തച്ഛാദരണം വിവോ തവ ബ സത്വാംശേവാസാസ്തൈജസദോ ദശേന്ദ്രിഗണതാമസാം തന്മാത്രം നവസോമരുത്പുരപദേ ശബ്ദോ ജനിത്വദ്ബലാത്

नोषे गुर्बुवनाण्ढनिर्मितिविदो देवैरमीभिस्तदा स्वम् नानाविधसूक्तिभिर्नुदगुण तत्त्वान्यमोविशम् चेष्ठा शक्तिमुदीर्यता निगडयन् हैरण्यमण्डम् व्यदाः अण्डम् तत्खलु पूर्वसृष्टसलिले तिष्ठः सहस्रम् समा നിർഭിന്ദ ചുർദ ജഗദ്രൂപം വിരാടാഹയം സാഹസ്രൈകര പാധമൂർധനിവഹൈർനിശേഷ ജീവാത്മകോ നിർതോസി മരുത്പുരാവസമാവർ മയാ